श्री सीतारामचंद्राभ्यां नमः। श्रीमद्वाल्मीकीय रामायणम् अयोध्याकाण्डं 43 सर्गः। ततः समीक्ष्य शयने सन्नं शोकेन पार्थिवं कौसल्यापुत्रशोकार्ता तम् उवाच महीपतिं राघवेन शार्दूले विषं मुक्त्वा हि जिह्मगा विचरिष्यति कैकेयी निर्मुक्तेव हि पन्नगी विवास्य रामं सुभगा लब्धकामा समाहिता त्रासयिष्यति मां भूयो दुष्टाहिरिव वेश्मनि। अथास्मिन् नगरे रामः चरन् भैक्षं गृहे वसेत् कामकारो वरं दातुम् अपि दासं ममात्मजं पातयित्वा तु कैकेय्या रामं स्थानाद्यथेष्टतः प्रविद्धो रक्षसां भागः पर्वणि वाहिताग्निना। नागराजगतिर्वीरो महाबाहुर्धनुर्धरः वनमाविशते नूनं सभार्यः सह लक्ष्मणः। वने त्वद्दृष्टदुःखानां कैकेय्यनुमते त्वया त्यक्तानां वनवासाय कान्यावस्था भविष्यति। ते रत्नहीनास्तरुणाः फलकाले विवासिताः कथं वत्स्यन्ति कृपणाः फलमूलैः कृताशनाः। अपिदानीं सकालः स्यान्मम शोकक्षयः शिवः सह भार्यं सह भ्राता पश्येयम् इह राघवम्। श्रुत्वैवोपस्थितौ वीरौ कदायोध्या भविष्यति यशस्विनी हृष्टजना सोच्छ्रितध्वजमालिनी। कदा प्रेक्ष्य नरव्याघ्रावरण्यात् पुनरागतौ भविष्यति पुरी हृष्टा समुद्र इव पर्वणि। कदायोध्यां महाबाहुः पुरीं वीरः प्रवेक्ष्यति पुरस्कृत्य रथे सीतां वृषभो गोवधूमिव। कदा प्राणिसहस्राणि राजमार्गे ममात्मजौ लाजैरवकरिष्यन्ति प्रविशन्तावरिन्दमौ। प्रविशन्तौ कदायोध्यां द्रक्ष्यामि शुभकुण्डलौ उदग्रायुधनिस्त्रिंशौ सशृङ्गाविव पर्वतौ। कदा सुमनसः कन्या द्विजातीनां फलानि च प्रदिशन्त्यः पुरीं हृष्टाः करिष्यन्ति प्रदक्षिणम्। कदा परिणतो बुद्ध्या वयसा चामरप्रभाः अभ्युपैष्यति धर्मात्मा सुवर्ष इव लालयन्। निःसंशयं मया मन्ये पुरा वीरकदर्यया पातु कामेषु वत्सेषु मातॄणां शातिताः स्तनाः। साहं गौरिव सिंहेन
विवत्सावत्सलाकृता कैकेय्या पुरुषव्याघ्र बालवत्सेव गौर्बलात् न हि तावत् गुणैर्जुष्टं सर्वशास्त्रविशारदम् एकपुत्रा विना पुत्रम् अहं जीवितुमुत्सहे न हि मे जीविते किञ्चित् सामर्थ्यम् इह कल्प्यते अपश्यन्त्याः प्रियं पुत्रं लक्ष्मणं च महाबलम् अयं हिमां दीपयतेऽद्यवह्निः तनूजशोकप्रभवो महाहितः महीं इमां रश्मिभिरुत्तमप्रभो यथा निदाघे भगवान् दिवाकरः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 43 सर्गः।